हरि ओम श्री गुरुभ्यो नमः. श्री सीतालक्ष्मण वरद शत्रुघ्न समेत श्रीरामचंद्र स्वामिने नमो नमः. श्रीमद् वाल्मीकि रामायणं सुंदरकांडं विंश सर्ग रावणानुनयः. सदां पतिव्रतां दीनां निरानन्दां तपस्विनीं सागारेर्मधुरैर्वाक्यैः अन्यदर्शयद रावणः. मां दृष्ट्वा नागनासोरो गुहमानास्तनोदरम् अदर्शनमिवात्मानं भयान्नेतुं त्वमिच्छसि. कामये त्वं विशालाक्षि बहुमन्युस्व मां प्रिये सर्वाङ्गगुणसम्पन्ने सर्वलोकमनोहरे. नेह केचिन्मनुष्या वा राक्षसा कामरूपिणः व्यवसर्पतु ते सीते भयं मत्तसमुत्थितम्. स्वधर्मो रक्षसां वीरो सर्वदैव ससंशयः गमनं वा परस्त्रीणां हरणं सम्भ्रमत्य वा. एवं चैतदकामां तु न त्वां स्पृच्छामि मैथिलीं कामं कामशरीरे मे यथा कामं प्रवर्ततां. देवी नेहभयं कार्यं मयि विश्वसिहि प्रिये प्रणयस्व च तत्त्वेन मैवं भू शोकलालसा. एकवेणीधरा शय्या ध्यानं मलिनमम्बरम् अस्तानीपुपवासश्च नैदान्योपयिकानि ते. विचित्राणि च माल्यानि चन्दनान्यबरूणि च विविधानि च वासांसि दिव्यान्याभरणानि च महार्हाणि च पानानि शयनान्यासनानि च. गीतं नृत्तं च वाद्यं च लभमां प्राप्य मैथिली श्रीरत्नमसिमैवं भोः कुरो गात्रेषु भूषणं. मां प्राप्य हि कथं नो स्यास्त्वम् अनर्हा सुविग्रहे. इदं ते चारुसञ्जातं यौवनं व्यतिवर्तते यदतीदं पुनर्नैति श्रोता शीघ्रमपामि वां. त्वां कृत्वो वरदो मन्ये रूपकर्ता स विश्वसृक् न हि रूपोपमान् त्वन्या तवास्ति शुभदर्शने. त्वां समासाद्य वैदेही रूपयौवनशालिनीं कः पुमानधिवर्तेत साक्षादपि पितामहः. यद्यत् पश्यामि ते गात्रं सीतांशु सदृशानने तस्मिंस्तस्मिन् पृथुश्रोणी चक्षुर्मम निबध्यते. भव मैथिली भार्या मे मोहमेनं विसर्जयां बह्वीनामुत्तमस्त्रीणां ममाग्रह महिषी भवा. लोकेभ्यो यानि रत्नानि सम्भ्रमत्यहृतानि मे तानि तेभिरु सर्वाणि राज्यं चैतदहं च ते. विजित्य पृथ्वीं सर्वां नानानगरमालिनीं जनकाय प्रदास्यामि तव हेतोर्विलासिनी. नेह पश्यामि लोकिन्यं यो मे प्रतिफलो भवेत् पश्य मे समुहद्वीर्या अप्रतिद्वन्द्वमाहवे. असकृत्संयुगे भग्ना मया विमृदितध्वजाः अशक्ता प्रत्यनीकेषु स्थातुं मम सुरासुराः. इच्छमं क्रियतामद्य प्रतिकर्मत्तमोत्तमं सप्रभान्यवसञ्जज्ञं तवाङ्गे भूषणानि च. साधु पश्यामि ते रूपं संयुक्तं प्रतिकर्मापि संयुक्ता दाक्षिण्येन वरानने. भुङ्क्ष भोगान् यथा कामं पिब भीरुरमस्व च यथेष्टं च प्रयच्छत्तं पृथ्वीं वा धनानि च. रमस्व मयि विश्रब्धा दुष्टमाज्ञापयस्व च मत्प्रभावाल्ललन्त्याश्च ललन्तं बान्धवास्तव. वृद्धिं ममानुपश्यत्वं श्रियं भद्रे यशश्च मे किं करिष्यसि रामेण सुभगे चिरमाससा. निक्षिप्तविजयो रामो ददश्चेर्वनगोचरः व्रतीस्तण्डिलशायी च सङ्गे जीवति मानवां. न हि वैदेही रामस्त्वं द्रष्टुं
वाप्युपलप्स्यते पुरोबलाकरैः शैलैर्मेघैर्ज्योत्स्नामिवावृतम् न चापि मम सस्ता त्वां प्राप्तुमर्हति राघवः हिरण्यकशिपुः कीर्तिम् इन्द्रहस्तगदामिव चारुस्मिते चारुदती चारुनेत्रे विलासिनी मनोहरसि मे भीरो सुवर्णापन्नगं यथा हृष्टौ कौशेयवसनां त्वन्येमप्यनलङ्कृतां त्वां दृष्ट्वा शेषु दारेषु हृदिं नोपलभाम्यहम् अन्तःपुरनिवासिन्या श्रिया सर्वगुणान्विताः यावत्यो मम सर्वासाम् ऐश्वर्यं कुरु जानकी मम ह्यसितके शान्ते त्रैलोक्यप्रवरा स्त्रियः तास्त्वं परिचरिष्यन्ति श्रियमप्सरसो यथा यानि वै श्रवणे शुभ्रो रत्नानि च धनानि च तानि लोकांश शुश्रोणि मां च भुङ्क्ष यथा सुखम् न रामस्तपसा देवी न बलेन न विक्रमैः न धनेन मया तुल्यः तेजसा यशसा विवाम् विभविहर रमस्व पुंसभोगान् धननिजयं प्रदिशामि मेदिनीं च मयिललने यथा सुखं त्वयि च समेत्य ललन्तु मां तवास्ते कुसुमिततरुजालसन्ददानि भ्रमरयुतानि समुद्रतीरचानि कनकविमलहारभूषिताङ्गी विहर मया सह भीरुकाननानि इति श्रीमद् रामायणे सुन्दरकाण्डे विंशसर्गः हरे राम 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 हरे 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 कृष्ण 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 हरे हरे सर्वं श्रीकृष्णार्पणमस्तु।